आदिशङ्कराचार्यविरचितगणेशभुजङ्गम् रणक्षूद्रघण्टानिनादाभिरामं चलत्ताण्डवो दण्डवत्पद्मतालं लसत्तुन्दिलाग्नोपरि व्यालहारं गणाधीशमि शानसूनुं तमीडे ध्वनिद्वं सवीणा लयोल्लासि स्फुरच्छुण्डदण्डोल्लसिद्वीजपुरं गलद्दर्पसौगन्ध्यलोलालिमालं गणाधीशमीशानसूनुं तमिळे प्रकाशजपारक्तरन्तप्रसून प्रवालप्रभातारुण ज्योतिरेकम् प्रलम्बोदरं वक्रतुण्डैकदन्तं गणाधीशमि शानसूनुमीडे विचित्रस्फुरद्रन्तमाला किरीटं किरीटोल्लसच्चन्द्ररेखाविभूषम् विभूषैकभूषं भवध्वं सहेतुं गणाधीशमि शानसूनुं तमीडे उदञ्चब्धुजावल्लरीदृश्यमूलो चलद्भ्रूलताविभ्रमभ्राजदक्षं मरुत्सुन्दरी चामरसेव्यमानम् गणाधीशमी तमीडे स्फुरन्निष्ठुरालोलपिङ्गाक्षितारं कृपाकोमलो दारलीलावतारं कलाबिन्दुगं गीयते योगिवर्ये गणाधीशमीशानसूनुं तमीडे यमेकाक्षरं निर्मलं निर्विकल्पं गुणातीतमानन्दमाकारशून्यं परम्पारमोकारमान्माय वदन्ति प्रगल्भं पुराणं तमीळे चिदानन्दसान्द्राय शान्ताय तुभ्यं नमो विश्वकर्त्रे च हर्त्रे चतुभ्यम् नमो नन्तलीलाय कैवल्यभासे नमो विश्वबीज सूनो इमं सुस्तवं प्रातरुत्थाय भक्त्या पठेद्यस्तु मर्त्यो लभेत् सर्वकामान् गणेशप्रसादेन सिद्ध्यन्ति वाचो गणेशे विभौ दुर्लभं किं प्रसन्ने